अस्तु, यथा क्रमं वयं प्रार्थनाश्लोकैः आरभामहे। ॐ वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। अस्तु, सर्वेभ्यो नमस्काराः। स्वागतम् अस्मिन् वर्गे। अद्य वयम् अस्माकं विसर्गसन्धि पठनम् अनुवर्तयामहे। अपि च किमपि नूतनं विषयमपि पठामः। अस्तु, अहं स्क्रीन् शेर् करोमि। अस्तु, दृश्यते किल मम स्क्रीन्? महोदय दृश्यते। अस्तु, उत्तमम्। यथा अहम् अस्तु गतसप्ताहे कक्षा न आसीत्, परन्तु तस्मात् पूर्वं कक्षा आसीत् यस्यां वयं विसर्गसन्धि पठनं कृतवन्तः। तत्र श्चुत्वसन्धेः विषये वयं पठितवन्तः। अहम् एकं पुनः वदामि। मुख्यः अंशः विसर्गसन्धेः विषये मुख्यः अंशः अस्ति। अत्र सन्धि चतुष्टयम् अस्ति। There are a set of 4 sandhis that in Visarga Sandhi there are many sandhis, but there are a set of 4 sandhis that work together, often work together. Te ke ityukte jashtva sandhihi, schutva sandhihi, shtutva sandhihi, chartva sandhihi iti tesham namani. अस्तु वा? अत्र एतद् वयं गतकक्षायां दृष्टवन्तः। इदानीं एकवारं किम् एते सन्धयः अस्तु वयं श्चुत्वम् इत्येव दृष्टवन्तः, परन्तु स्थूलतया जष्ट्वं श्चुत्वम् इति सर्वं किम् इति इदानीं पश्यामः। अत्र मम प्रथमः प्रश्नः अस्ति, किमर्थम् एवम् अथवा एतादृशानि नामानि? जष्ट्वम् इत्युक्ते तत्र जश् इत्युक्ते किम्? किमर्थं तत्र जष्ट्वम्? आम् आम्, तत् अस्ति। आम्, जश् इत्युक्ते प्रत्याहारः, आदेशम् अनुसृत्य, आगमम् अनुसृत्य इदानीं नास्ति, इतोपि सन्ति। नमुडागमसन्धिः इति अस्ति, तत्र आगम विषयाः सन्ति। अत्र सर्वे आदेशाः एव। जष्ट्वं श्चुत्वं ष्टुत्वं चर्त्वं, तत्र जष्ट्वसन्धौ जश् इति आदेशः, श्चुत्वसन्धौ श्चु इति आदेशः, ष्टुत्वसन्धौ ष्टु इति आदेशः, अपि च चर्त्वसन्धौ चर् इति आदेशः भवति। इदानीम् एते सर्वे के इति एकवारं पश्यामः। अत्र अहं किं करोमि, अत्र गमिष्यामि।
माहेश्वरसूत्राणि सन्ति अथवा शिवसूत्राणि एतद् वयम् एकवारं वदामः माहेश्वरसूत्राणां एकवारं पठनं कुर्मः भवन्तः एतद् जानन्ति वा एतस्य किं किम् इति अस्तु अत्र दत्तमस्ति नृत्तावसाने नटराजराजो ननादढक्कां नवपञ्चवारम् उद्धर्तुकाम सनकादिसिद्धान् एतन्विमर्श्य शिवसूत्रजालम् अस्तु द्वितीयस्य भागस्य इदानीं चिन्ता मास्तु प्रथमे भागे किम् अस्ति इति अहं प्रथमं वदामि नृत्तावसाने अवसानं नाम किम् At the time of अन्ते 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 अस्तु अस्तु अवसानम् इत्युक्ते ब्रेक् तत्र किमपि सः नृत्यति किमपि अवसानम् अथवा कोऽपि अवसानम् अस्ति तदनन्तरं पुनः सः नृत्यति इति अर्थः नृत्यस्य अवसाने नटराजराजः इत्युक्ते शिवः ढक्कां नवपञ्चवारं ननाद ननाद इत्युक्ते नादितवान् इति अत्र क्रियापदं लिट् लकारः इति तद् वयम् अग्रे तदपि द्रक्ष्यामः नद् टु मेक् अ सौण्ड् इति टु थण्डर् किमपि अत्र ननाद नदामि अस्तु नदति इति ननाद इत्युक्ते पास्ट् टेन्स् सः ढक्कां ननाद कतिवारं नवपञ्चवारम् अथवा किं 9 + 5 इति 14वारम् इति अर्थः परन्तु for the sake of the meter नवपञ्चवारम् इति अत्र अस्ति इति अहं चिन्तयामि शिवः ढक्कां ननाद ढक्कां ननाद ढक्का इत्युक्ते भवन्तः जानन्ति किल some kind of drum इति तद् सः 14वारं ननाद he made a sound with it प्रायः वयं ढक्कां नदामः चेत् तत्र डम् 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 इति शब्दः आगच्छति परन्तु महर्षिः पाणिनिः डम् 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 इति न शृणोति सः एवं श्रुतवान् ऐ उण् ऋलिक् ए ओङ् ऐ औच् इति सः श्रुतवान् प्रत्येकं नादस्य समये सः एवं श्रुतवान् इति तत्र कथा अस्ति तथा सः महर्षिः पाणिनिः एतत् सर्वं श्रुतवान् यदा शिवः ढक्कां ननाद अस्तु वा अस्तु एतत् अग्रिमं किम् इत्युक्ते एषः श्लोकः किं नन्दिकेश्वरकाशिका इति एकः ग्रन्थः अस्ति तस्मिन् ग्रन्थे शिवसूत्रस्य किं वर्णनम् अथवा विवरणं दीयते what is the actual significance between or behind these sounds iti details diyate tasmin pustake yeshah shlokah agacchati tasmin granthe tatra this is a different context uddhartu kama sanakadi siddhant sanakadi ityukte tatra some brahma iti chintayamah sanadi am एतद् विमर्शे इति शिवसूत्रजालम् इदानीं ननाद ढक्कां नवपञ्चवारं so the sound that came out एतद् एषः शब्दः इति अर्थः एतत् विमर्शे विमर्शे इत्युक्ते विवरणं ददामि इति अर्थः शिवसूत्रजालं एतद् शिवसूत्रजालं विमर्शे this kind of a net of sounds
जालम् इत्युक्ते नेट् आर् सम् कैण्ड् आफ् अरेञ्ज्मेण्ट् एतद् अहं विमर्शे इत्युक्ते ऐ विल् एक्स्प्लेन् इति तस्मिन् ग्रन्थे उच्यते। अस्तु, इदानीं वयं अत्र माहेश्वरसूत्राणि अथवा शिवसूत्राणि इति उच्यते, यतः शिवात् शिवतः एते शब्दाः आगच्छन्ति इति कृत्वा। अस्तु, एकवारं वयम् एतदपि वदामः। अहं वदामि, भवन्तः कृपया अनुवदन्तु। अस्तु, एकः अथवा एका एव अन्म्यूट् कृत्वा अनुवदन्तु। अन्ये सर्वे कृपया वदन्तु, परन्तु ध्वनिमुखे भवन्तु। प्लीस् बी आन् म्यूट्। कः अनुवक्तुम् इच्छति? अस्तु, भाग्या महोदय, कृपया भवती एव अन्म्यूट् मध्ये भवतु। सर्वे कृपया म्यूट् मध्ये गच्छन्तु, अपि च अनुवदन्तु। अस्तु, नमस्ते शारदा महोदय, नमस्ते। किं कोऽपि प्रश्नः अस्ति वा? अस्तु अस्तु अस्तु, उत्तमं। कृपया भवती म्यूट् मध्ये गच्छतु। इदानीं वयं माहेश्वरसूत्राणि वदामः, भवन्तः सर्वे कृपया अनुवदन्तु। अस्तु, अथ माहेश्वरसूत्राणि अ इ उण् ऋ लिक् ए ओङ् ऐ औच् हय वरट् लन् ञमङणनं झभञ् घढधश् जबगडदश् खफ छठथ छटतव कपय्य शशसर हल् इति माहेश्वराणि सूत्राणि। अस्तु, पुनः एकवारम्। अथ माहेश्वरसूत्राणि अ इ उण् ऋ लिक् ए ओङ् ऐ औच् हय वरट् लन् ञमङणनं झभञ् घढधश् जबगडदश् खफ छठथ छटतव कपय्य शशसर हल् इति माहेश्वराणि सूत्राणि। अस्तु, उत्तमं, धन्यवादः। अत्र भवन्तः प्रायः जानन्ति यत् प्रत्याहारः इति एकः विषयः अस्ति। There is a concept called प्रत्याहार. Again, this is a purely grammatical concept. अत्र किं क्रियते इत्युक्ते it is a way of referring to a sequence of swaras in a compact way. अत्र उदाहरणार्थम् अच् इति वदामः।
अच् इत्युक्ते अकारात् आरभ्य चकारपर्यन्तं ये अक्षराः सन्ति ते सर्वे इति अत्र so the last halanta in each group, this nakara, kakara, nakara, chakara, ucharanartham eva, it is only for saying and for identification. You don't actually include those when you count the aksharas. Idanim ach iti vadamah chete a I u r l ए ओ ऐ औ इति सर्वे स्वराः इति चिन्तयामः अत्र अकारात् आरभ्य औकार पर्यन्तम् अत्रैव इदानीं भवन्तः प्रष्टुम् अर्हन्ति अत्र आकारः ईकारः दीर्घ प्लुत इति भेदाः सन्ति ते कुत्र सन्ति इत्युक्ते according to the tradition akara includes the akara akara as well as the pluta version. They are all included in this. Parantu a I u r l e o I au iti. Atah eva प्लुतवर्षः किं? What is प्लुतवर्ष? प्लुता इत्युक्ते ह्रस्व इत्युक्ते अ इति ते वदन्ति एकमात्र पर्यन्तं यत् उच्यते तद् ह्रस्व स्वरः इति मात्रा द्वयं यस्य उच्चारणम् अस्ति सः दीर्घः इति इदानीम् अ आ इति डबल द टाइम इति उच्यते तथा प्लुतः इति it is actually an even more extended version मात्रा त्रयं यावत् उच्यते so आ इति उदाहरणार्थं संबोधन प्रथमः समये इदानीं कोऽपि दूरे अस्ति कृष्ण इति एकः कृष्णः दूरे अस्ति तर्हि कृष्णा इति वयं वदामः तत्र आ इति अन्ते यत् अस्ति तद् इलाङ्गेटेड् अस्ति दीर्घकालात् वयं वदामः तस्य प्लुतः इति उच्यते अपि च there are many more pluta usages. I'm only saying one. Vedeshu api santi, but it's the just elongation of the time of utterance. Iti. धन्यवादः. Atra ach प्रश्नः वा? अण् इत्युक्ते अ इ उन् उत अ इ उ ऋलक् ए ओङ् ऐ औच् अस्तु अहं तत् वदामि उत्तमः प्रश्नः अहं वदामि अत्र प्रथमम् एकं वदामि अच् इति सर्वे स्वराः तदर्थमेव अजन्त इति वयं वदामः अच् अन्ते अस्ति चेत् अजन्त शब्दाः इति वदामः अत्र हल् इत्यपि अस्ति हल् इत्युक्ते ह कारात् आरभ्य अत्र लकारपर्यन्तं हय वर ल नमनन जभ घट ध जब गडद खप चटत चटत कप शशस ह सर्वे सर्वाणि व्यञ्जनानि all the consonants हल् इति उच्यते हल् इति प्रत्याहारेण गृह्यन्ते अतः ह आरभ्य ल पर्यन्तम् अस्तु अत्र हकारद्वयम् अस्ति किमर्थं हकारद्वयम् अस्ति अत्र न इति ऐ उन् इत्यत्रापि अस्ति लन् इत्यत्रापि अस्ति किमर्थम् इति प्रश्नाः सन्ति तद् अग्रे वक्ष्यामि परन्तु इदानीं हल् इत्युक्ते सर्वे सर्वाणि व्यञ्जनानि इति चिन्तयन्तु इट् इस् स्टार्टिङ्ग् फ्रम् दिस् ह extending to the end so hal iti तदर्थमेव हलन्त शब्दाः इति वयं वदामः हलन्त शब्दाः इत्युक्ते at the end there is a consonant इति अर्थः अस्तु वा अवगतं वा इदानीम् अस्तु प्रायः अण् इत्युक्ते अ इ उ केवलम् एते स्वराः वा अथवा अ इ उ ऋ ए ओ ऐ औ हय वर ल इति सर्वे अक्षराः वा इत्युक्ते
अस्तु तत् सूत्रम् अनुसृत्य it depends on the सूत्रं प्रायः it covers everything, but there is one instance in which the only the u are covered by tat sarvam astu idanim chinta mastu, we are not going too deep into the sutrani, parantu evam kramah asti. Api cha hal ityukte it is always all the व्यञ्जनानि. अस्तु इदानीम् अस्माकं सन्धिपठने के प्रत्याहाराः सन्ति इति एकवारं पश्यामः. अत्र जष्ट्वं प्रश्नः वा? What is the meaning of uddartu kamah? अस्तु अस्तु अत्र उद्धर्तु कामः उद्धरति इत्युक्ते uplift इति उद्धर्तु कामः इत्युक्ते desirous of uplifting them. सत्यं desirous of uplifting them इत्युक्ते सनकादि सिद्धाः desirous of helping them iti chintayami, helping them evolve. शिवसूत्रं जालं जालस्य विवरणं करोमि. I will explain the शिवसूत्र जालम् इति. यः ग्रन्थकारः अस्ति, whoever wrote the Kashika, नन्दिकेश्वर Kashika, he is saying this. अस्तु, धन्यवादः. अस्तु, अत्र अस्माकं पठने एते सर्वे सन्ति. एकवारम् अहं तत् अन्यत्र लेपयामि. एतद् वयं पठितवन्तः. अस्तु, एतद् वयं न पठितवन्तः, चिन्ता नास्ति. अद्य तिथिः अस्तु. अत्र जश् प्रथमं जश् किम् इति वयं पश्यामः. अस्तु, इदानीम् अहं पृच्छामि, भवन्तः कृपया उत्तरं वदन्तु. यम् अहं पृच्छामि सः अथवा सा एव कृपया वदतु, उत्तरं वदतु. इदानीं प्रिया महोदय नमस्कारः. भवती नमस्ते, भवती कृपया वदतु जश् इत्युक्ते के अक्षराः सन्ति तत्र? जश् ज ब ग ड दश्. अस्तु, ज ब ग ड दश्. एते के वाट्? अस्तु, अत्र ज ब ग ड द इति पञ्च अक्षराः सन्ति. ते के? वाट् आर् दे? तृतीयस्तरस्य वर्गीयव्यञ्जनान्याः तृतीयस्तरस्य आवलिः. सत्यम्. अत्र वयं किम् अत्र वयं पश्यामः चेत् ज ब ग ड द इति अत्र वर्गतृतीयाः इति. वर्गतृतीयाः, द थर्ड letter of each varga, jaba gadada iti. अतः अत्र जश् इत्युक्ते वर्गतृतीयाः इति. वर्गतृतीयाः एवं. This is the important thing to remember. Jash ityukte jaba gadada, which is the vargatrityaha iti. Astu, idanim shutvam shtutvam iti tyajamah idanim. There is no pratyaharaha there. Chartvam ityatra vayam pashyamah. Aham ekam va prichami saha atava sa eva kripaya vadatu. Char kim iti idanim. सूर्या महोदय भवती वदति वा चर् नाम किम्? उत्तमम्.
अतः च आरभ्य रकारः तं ये अक्षराः सन्ति तत् ते आदेशः आम् सत्यं ते आदेशरूपेण आगच्छन्ति चर्त्वसन्धेः सन्धौ तत् सत्यम् अत्र के अक्षराः इत्युक्ते च ट त कप श श स च ट त कप श श स इति इदानीं श श स इति त्यजामः श श स इति इदानीं पार्श्वे स्थापयामः त्यजामः अवशिष्टाः अक्षराः सन्ति च ट त कप च ट त कप सूर्य महोदय भवती एव वदतु च ट त कप नाम किम् प्रथम वर्गे प्रथम अक्षराः आवलिं यः सन्ति ते आदेशरूपेण भवति उत्तमं वर्गप्रथमाः प्लस ऑफ कोर्स श श स इति परन्तु you don't need to worry about sh sh sa अनन्तरम् अहं वदामि किमर्थम् इत्युक्ते they are the same adesha there's no change really अतः the thing you have to concentrate on is वर्गप्रथमाः अतः इदानीं किं ज्ञायते जश् इत्युक्ते वर्गतृतीयाः चर् इत्युक्ते वर्गप्रथमाः प्लस श श स इदानीं एतद् पार्श्वे स्थापयामः चिन्ता मास्तु वर्गप्रथमाः इत्येव मनसः किम् आदौ भवतु वर्गप्रथमाः इति चिन्तयन्तु अस्तु अतः एतद् कृपया मनसि पुनः स्थापयन्तु जश् वर्गतृतीयाः चर् वर्गप्रथमाः इति अस्तु इदानीं स्चुत्वं किं स्चु किम् इति अहं पूर्वम् उक्तवान् स्चु इत्युक्ते शकारः प्लस् चु इदानीम् एकनिमिषं कोऽपि किमपि न वदतु अहं पृच्छामि इदानीं जनेम महोदय भवान् जानाति वा चु इत्युक्ते किम् माहेश्वरसूत्राणि प्रत्याहारः नास्ति चु अहं गतवर्गे उक्तवान् अस्तु चिन्ता नास्ति अन्यः कोऽपि जानाति वा एव खलु भवन्तः श्रोतुं शक्नुवन्ति वा अहं श्रोतुं न शक्नोमि आम् किमपि वदन्तु भवन्तः अहं न शृणोमि किमपि वयं वदामः न श्रूयते वा महोदय एकवारं किमपि अभवत् मम हेड्फोन्स् इत्यनेन अहं शृणोमि वयं श्रोतुं न शक्नुमः महोदय वयं वदामः अस्तु अत्र किमपि कार्यं न करोति चिन्ता नास्ति इदानीं स्चू नाम किं जनेव महोदय भवान् उक्तवान् वा I don't know whether it is included. पंच च वर्ग अत्र शकारः अपि च चवर्गस्य व्यञ्जनानि सर्वे अत्र चु ते सर्वे आदेशरूपेण आगच्छन्ति कुत्र श्चुत्वसन्धौ अपि च तथा एव ष्टुत्वसन्धिः इति अस्ति अस्तु इदानीं आम् शकारः प्लस तवर्गः टाटा दाढ न
अस्तु वा अत्र प्रत्याहारः नास्ति स्चु ष्टु इत्यत्र प्रत्याहारः नास्ति अस्तु तर्हि एवं अस्माकं मनसि एवं भवतु whenever you deal with the तृतीय वर्ग तृतीय अक्षरः अस्ति आदेश it is जश्त्व सन्धि वर्ग प्रथमः it is चर्त्व सन्धि and चवर्ग is the आदेश इत्युक्ते प्रायः श्चुत्व सन्धि टवर्गः आदेशः चेत् ष्टुत्व सन्धिः इति मनसि स्थापयन्तु प्रायः सर्वदा इति नास्ति प्रायः तद अनन्तरं the most important example अत्र अहं दर्शितवान् सत् चित् इति एतद् बहु मुख्यम् उदाहरणम् अतः कृपया मनसि निदधातु सत् चित् this is the beginning form तदनन्तरम् अत्र तकारस्य दकारः आदेशः जष्ट्व सन्धेः कारणात् so the varga tritiyam is the substitution तदनन्तरं श्चुत्वम् इति कारणात् जकारः आदेशः जकारः इत्युक्ते चवर्गस्य क्रमशः यः अक्षरः अस्ति सः so the dakara is third similarly jakara is also third in the chavarga तथा श्चुत्वम् इति आगच्छति अनन्तरं चर्त्वम् चर्त्वम् इति वर्ग प्रथमः so the jakaras वर्ग प्रथमः is जकारस्य वर्ग प्रथमः अस्ति चकारः चकारः अस्ति तस्य प्रथमः चकारः अतः सच् चित् इति अन्ते रूपं सिद्ध्यति अतः प्रथमं जष्ट्वम् अनन्तरं श्चुत्वम् अनन्तरं चर्त्वम् इति अत्र the reason I'm telling this is when you take sat plus chit you can even directly apply chartva sandhihi you can even directly apply schutva sandhihi you can directly apply jashtva sandhihi parantu kramaha asti there is an order in which you have to apply these and the order is prathamam jashtvam anantaram schutvam athava shtutvam anantaram chartvam iti केचन किं कुर्वन्ति सत् प्लस् चित् प्रथममेव अहं चर्त्वं करोमि इति कृत्वा ते सत् तकारस्य चकारः आदेशः इति कल्पयन्ति तदपि पाणिनीयक्रमे तथा नास्ति परन्तु अन्तिमरूपं तथापि सिद्ध्यति like that also you can get the final form but it is not the Paniniya krama the Paniniya krama goes as follows Pratamam jashtvam, anantaram schutvam, anantaram chartvam iti. In many Sandhi books, including in the Atra Samskrita Bharatyaha Gita Praveshaha iti ekam pustakam asti. Here also they confuse. In some cases they apply these in different orders and so on. Ataha etad kripaya manasi sthapayantu. This order of application. Kimartham ityukte this is how Ashtadhyayi is designed in the Visarga Sandhi part. Whichever sutram comes first, tasya eva pradhanyam iti chintayantu. Ataha pratamam jashtvam. So atra aham darshayami jashtvam ityasya jalam सूत्रपाठ जलां जशोन्ते इति अत्र संख्यां दर्शयन्तु संख्यां लक्षयन्तु अत्र संख्या अस्ति जष्ट्वसन्धेः संख्या एवं भवति इति अनन्तरं श्चुत्वम् इत्यस्य स्तोः चुनाश्चुः इति इत्यत्र एवं क्रमः भवति
संख्या अपि च अन्ते चर्त्वं खरी च इति खरी अत्र किम् एवं संख्या भवति अत्र पश्यन्तु 8.2.39 इति 8.4.40 8.4.55 इति अतः प्रथमम् आगच्छति जष्ट्वम् अनन्तरं श्चुत्वम् अनन्तरं चर्त्वम् अत्र 41 इति ष्टुत्वम् इति अतः तद् श्चुत्वम् इत्यस्मात् अनन्तरम् आगच्छति अत्र कृपया लक्षयन्तु दिस् इस् दि आर्डर् प्लीस् कीप् दिस् इन् मैण्ड् इदानीं वयं जष्ट्वसन्धेः विषये वयं पठामः प्रथमं वयं जष्ट्वसन्धेः विषयं इतोपि किञ्चित् पठामः जष्ट्वसन्धिः जष्ट्वं नाम वर्गतृतीयाः आदेशरूपेण आगच्छन्ति कदा इत्युक्ते अस्तु कदा इत्युक्ते पदस्य अन्ते इति चिन्तयामः इदानीं तत् पर्याप्तं देर् आर् मोर् जष्ट्वसन्धिस् बट् द प्रिडामिनेण्ट्लि यूस्ड् जष्ट्वसन्धि इस् जलां जशोन्ते इति पदस्य अन्ते पदस्य अन्ते जलां जशः अस्तु एतद् किम् इति वयं पश्यामः जल् नाम किं तत्सर्वम् इदानीं मास्तु चिन्ता मास्तु वेन् यु सी जल् इत्युक्ते तत्र स्थानी अस्ति सो ओन्ली दी स्थानीस् केन् गेट् द आदेश बट् चिन्ता नास्ति तत्सर्वम् इदानीं इट् विल् कम् वेरि न्याचुरलि एतदेव लक्षयन्तु वाक् वाग् इति आगच्छति अत्र अन्ते अस्ति इति कारणात् ककारस्य गकारः तथा एव लिड् इत्यस्य लिड् इति वर्गतृतीयः एव आदेशः जश् इत्युक्ते वर्गतृतीयः तत् तत्र तद् त्रिष्टुप् इत्यत्र त्रिष्टुब् इति एवं अस्ति the one exception the one thing that is a special case iti chete shakarasya dakarah bhavati iti so the shakara whenever you see shakara it gets replaced with dakara tad kim ityukte tatra uchcharana sthanam iti sarvam asti kim ऋटुरषाणां मूर्धा इति सूत्रमस्ति so you replace the shakara because the shakara is not a vargiya vyanjanam you replace it with the vargiya vyanjanam that is closest in uchcharana sthanam point of articulation and this shakara and tavarga are the closest ऋटुरषाणां मूर्धा iti agachati so it is replaced with dakara एतदेव इदानीं स्मरन्तु एतत् पर्याप्तं द वर्गतृतीयाः आर् द आदेशाः फार् शकार इट् इस् डकार इति मनसि स्थापयन्तु तद् पर्याप्तं देर् आर् सो मेनी मोर् एक्सेप्शन्स् एतत् सर्वं परन्तु दिस् कवर्स् द मेजॉरिटी सो डोंट वरी एंड इवन इन आवर बुक एग्जाम्पल्स् आर् वेरी सिम्पल अस्तु इदानीं वयं पुस्तकविषये गच्छामः तत्र के अभ्यासाः दत्ताः जष्ट्वसन्धिः इति अस्तु एकनिमिषम् अहम् एतद् पुनः कार्यं करोति वा इति परिशीलयामि इदानीं श्रूयते वा आं महोदय अस्तु इदानीं वयं पठनम् आरभामहे
नरेश महोदय भवान् कृपया आरम्भं करोतु। कुत्र जष्ट्व सन्धि study the following examples. उत्तमाः बालाः सूर्योदयात् प्रागेव उत्तिष्ठन्ति। षडाननः शिवस्य धन्यवादः नरेश महोदय। अत्र अस्तु, भवान् ऊहितुं शक्नोति वा अत्र प्रागेव इत्युक्ते किम्? प्राक् एव। प्राक् एव, तत्र ककारः प्राक्, प्राक् एव इति। अस्तु, उत्तमम्। प्राक् इत्यस्य कः अर्थः? अर्थः तु न जानामि। सत्यं, सूर्योदयात् पूर्वं, सूर्योदयात् बिफोर् सन्रैस् इति अर्थः। अस्तु, उत्तमम्। अग्रे वेङ्कटरामन् महोदय, भवान् कृपया द्वितीयं वाक्यं पठतु। षडाननः शिवस्य पुत्रः। षडाननः शिवस्य पुत्रः। षडाननः षड् सम्यक्, षष् आननः। सत्यं, षड् इति आदेशः। ओ, अत्र अस्तु। So as usual here they have confused. They are saying it is shat plus ananah. Astu, tadapi chintayitum shaknumah. Shadananah, shat ananah. Parantu vastutah shash plus ananah ityeva. Shash plus ananah. Astu. Parantu shat iti by some other means, if you get shat, tatrapi shad ityeva rupam bhavati. अस्तु, उत्तमं, धन्यवादः। अग्रे हेमा महोदय, भवती तृतीयं वाक्यं। जगद्गुरुः अस्मान् पातु। जगत् गुरुः। सत्यम्। अत्र जगत् गुरुः, तत्र तकारस्य तस्य वर्गतृतीयः आगच्छति, आदेशरूपेण दकारः आगच्छति, अतः जगत् गुरुः इति। अस्तु, अत्र प्रश्नाः सन्ति वा? सर्वत्र आदेशः वर्गतृतीयः इति। महोदय, किमर्थम् अत्र जस्त्वसन्धि भवति? इदानीं पदस्य अन्ते इति चिन्तयतु, तावदेव। So it must be at the end of the word. If there is a consonant at the end of the word, अस्तु, तत्र नियमाः सन्ति। तत्र अत्र अन्ते इति निमित्तं जलाम् इति स्थानी तत्सर्वम् अस्ति, परन्तु इदानीं चिन्ता मास्तु। इफ् इट् इस् एट् दि एण्ड् आफ् अ वर्ड्, तदा जष्ट्वं भवति इति चिन्तयतु। अत्र प्राक् प्लस् एव, तत्र ककारः अन्ते अस्ति, प्राक् एव। षडाननः, अत्र समासः क्रियते। The first padam is shash अथवा षट्, अतः अन्ते टकारः अथवा शकारः अस्ति, षडाननः। जगत् गुरुः, जगतः गुरुः इति समासः क्रियते, तत्रापि जगत् इति अन्ते तकारः भवति, जगद् गुरुः इति आगच्छति। एवं चिन्तयतु।
तदर्थमेव अहं स्थानी किं निमित्तं किम् इति तावद् न उक्तवान् whenever it is at the end इति चिन्तयतु अस्तु महोदय प्रथमपदस्य अन्ते किमपि वर्णः व्यञ्जनः वर्णः अस्ति चेत् तत्र द्वित्वसन्धि भवति इति इदानीं स्थूलतया चिन्तयतु अस्तु Even at the end of a sentence, end of a sentence mostly. Asti eva. Okay. I remember there is some other rule for that. Na smarami, drishtva vadami. No problem. Astu. Anuradha Mahoday, bhavati eva chaturtham vakyam karotu. Tena mahad yashah sampaditam. Mahad yashah. Takarasya sthane dakarah bhavati. Adeshah bhavati. Mahat Tena yashah. Uttam. Mahad yashah sampaditam. Uttam. Yashah is napumsakama. Satyam. Okay. Parantu yashas iti यशः यशसि यशांसि Okay. यशः यशसि यशांसि परन्तु यदि पुल्लिङ्गः वा नपुंसकलिङ्गः वा स्त्रीलिङ्गः वा अपि महत् इति महत्येव तिष्ठति if you split it may be महान् यशः अथवा महत् यशः for strilinga it will be mahati kimapi mahati vedana kimapi महती चमु महतीं चमु mahatim chamam satyam parantu whenever you do a samasa the form is the same mahat will either remain as mahat or sometimes it will be maha tavadeva in all three genders. Okay, I was looking at sampaditam, it was no, so that is why I thought yashah must be napumsakam. Uttamam sampaditam iti tasya visheshanam asti. Your teaching only, I remembered. Astu uttamam sampaditam iti napumsakah. Dhanyawadaः. Thank you. उत्तमम् अग्रे वयं गच्छामः शारदा महोदय भवती अग्रिमं करोतु अब्जं सुन्दरं अस्ति अब्जं अप् पकार replaced by third letter pakara अब्जं सुन्दरं अस्ति just one आम् सत्यम् अत्र अब्जम् अब्जम् इत्यत्र बकारः lotus isn't it jam lotus that is born in water जलजम् अब्जम् सत्यम् अस्तु परमेश्वरन् महोदय भवान् अग्रिमं करोतु व्याकरणे अचन्ताः इति उच्यन्ते अत्र क्षम्यतां षष्ठं सम्यक् अभिहितं भवत्या अत्र सम्यक् अभिहितं इति भवति सम्यक् गकारस्य स्थाने ककारः सम्यक् अभिहितम् उत्तमं सम्यक् सम्यग् सम्यग् अभिहितं भवत्या इति अस्तु सम्यक् अभिहितम् इत्यस्य कः अर्थः स्पष्टतया शोन् स्पष्टतया शोन् अभिहितं दृश्यते तत्र अभिहितम् इत्यस्य अस्तु अर्थाः सन्ति बहवः परन्तु प्रायः एकः अर्थः अस्ति डिक्लेर्ड् अथवा सेड् अस्तु उक्तम् इति वक्तुं शक्नुमः सो आङ्ग्लभाषायामपि टेल् से डिक्लेर् प्रोक्लेम् इति almost the same meaning बहवः शब्दाः सन्ति किल and there are many words there are many verbs तथा एव संस्कृते अपि कथयति वदति वक्ति अभिददाति अत्र अभिहितं
एवं विवृणोति. So there are many similar sounding. इदानीं वयं पर्यायपदानि इति स्वीकुर्मः, परन्तु प्रायः प्राचीनकाले किं तत्र सूक्ष्मभेदाः आसन्. There were slight differences in meaning between all of these. अत्र अभिहितम् इत्यस्य मम अवगमने proclaim अथवा declare अथवा explain तथा किमपि अर्थः अस्ति. सम्यक् अभिहितं भवत्या. It was told well by you. So told इत्युक्ते declared well by you. किमपि तथा. अस्तु, अग्रे वयं गच्छामः. इदानीं कस्य क्रमः? भाग्या महोदय, भवती अग्रिमं सप्तमं वाक्यं कृपया पठतु. अपारः अब्धिः कस्मिन् आश्चर्यं न जनयति. अब्धिः अप् प्लस् धिः. पकारस्य स्थाने बकार आदेशः भवति. सत्यम्. अत्र अब्धिः नाम किम्? अप् अप् इत्युक्ते जलम्. अब्धिः धारयति. अब्धिः ओशन्, रैट्? अब्धिः ओशन्. सत्यं सत्यं. जलधिः जलधिः जलधिः. What is dihi? दिहि तत्र contains dharati किमपि. This is actually a प्रत्यय किम् उच्यते समासः तत्र उपपद समासः. There is a name for this. इदानीं अब्जम् अम्बुनि जायते इति अम्बुजम् अथवा whenever you see the ja at the end, jayate, born or generated out of something. Varijam, pankajam. Upapada tatpurusham. Upapada tatpurusham. Upapada tatpurusha samasa iti nayate. Atrapi tatha eva. There are certain letters that indicate specific things. Jaladaha and jaladi. Jaladaha is megha. Jaladi is osha. One gives and one contains. Can you say that again? Jaladaha is contained. Jaladihi is ocean, that which contains. Jaladaha, jalam dadati. Jalam dadati. Clouds. Just one letter. That is why Sanskrit is so precise. Yeah. So if you add da, it is in the sense of dadati. If you add ja, it is in the sense of jayate. Tata, if you add kim astu varadaha iti vayam Saraswati namastubhyam varade iti vadamah kila. Varade ityukte varada. Varam dadati. Varam dadati. Ya varam dadati sa varada iti uchyate. So this adding this single da or a ja, there are many others like abdihi. Will give a certain and there is one verbal meaning. Kritagnaha and kritagnaha. Kritagnaha, kritam janati iti, kritam hanti iti. Just one letter, how it gives the opposite meaning. Satyam, satyam. Kritagnaha, janati iti. Nyaha, samskritagnaha ityukte samskritam janati iti artha. And this nyaha at the end. Kritagnaha. Kritagnaha is grateful, one who for Kritagnaha is janati. Ungrateful. One who is not grateful. Satyam, satyam. Atra gnanti iti. Athava hanti iti chintayetu. Hanti. Hanti. Hanti ityasya bahuvachanam gnanti. Tatreva shatrun hanti. Shatrugnaha. Shatrugnaha iti agachati. So if you see this particle gna at the end, it means someone who destroys that iti. Evam, there are probably a few more. Evam matra. Astu. Aparaha abdihi kasmin ascharya na janayati iti. Limitless ocean, who it does not
generate surprise iti. In whom does it not? Astu agre punah Janev Mahoday bhavan kripaya agrimam. स्वरान्ताः व्याकरणे अचन्ताः इति उच्यन्ते. अचन्ताः अच् प्लस् अन्तः. उत्तमम्. अन्ताः वा अच् प्लस् अन्ताः? अच् प्लस् अन्ताः. अच् अन्ते येषां ते अजन्ताः इति उच्यते. That is how you split the samasa. अस्तु समासविषये वयं समास पठनसमये बहुव्रीः समासः. अस्तु अजन्ताः. अनन्तरं इदानीं सूर्या महोदय भवती अग्रिमं करोतु. महोदय प्रश्नः अस्ति, क्षम्यताम्. षट् आननः इत्युक्ते षट् संख्या मुखम् इति अहं चिन्तितवती. किमर्थं षष् इत्युक्ते किं विवरणं? षष्येव वस्तुतः वास्तविकं प्रातिपदिकं. For the number 6, the pratipadikam is shash, not shat or shad. बालः षडपि कदलीफलानि खादितवान्. षट् प्लस् टकारः डकारः भवति. षट् प्लस् अपि षडपि. उत्तमम् उत्तमम्. अस्तु शशपि भवितुम् अर्हति तत्र. भवितुम् अर्हति, सत्यम्. अत्र अस्तु सूक्ष्मभेदः अस्ति. सो वेन् यू षडाननः इत्यत्र षष् आननाः यस्य he who has 6 faces इति तत्र समासः क्रियते. So when you do a samasa, you combine both the pratipadikams usually. अतः षष् प्लस् आननः इति. परन्तु अत्र षट् अपि इति पृथक् पृथक् शब्दद्वयम् अस्ति. They are two separate words. They are not joined by a samasa. They are just joined by the sandhi itself. That is sandhi. So it is a little different. अत्र षट् इत्येव प्रथमा विभक्ति एकवचन रूपं भवति. अत्र प्रातिपदिकं वक्तुं न शक्यते. परन्तु एतत् अस्तु सूक्ष्मविषयाः, सटल डिफरेन्सेस्. अग्रे वेङ्कटरामन् महोदय भवान् एव समापयतु कृपया. किमपि न श्रूयते. अशोकः सम्प्राप्तिदि ख्यातः आसीत्. सम्प्राप्तिदि सम्राट् इति वर्ण इति तृतीयवर्गं ड इति आदेशः भवति. उत्तमं. सम्राट् इति सम्राडिति इति. अस्तु सम्राट् इत्युक्ते किं नाम किं, तस्य कः अर्थः? सम्राट् चक्रवर्ती एम्परर् सम्यक् राज्ञं करोति. अस्तु अस्तु प्रायः आम् कार्यं मेबि आम् प्रायः आम्. सम्राट् सम्राट्. अस्तु उत्तमं. भवान् पुनः वदतु कृपया. सम्राट् इति राज्ञः इति चिन्तयामः. राजा महाराजः. अस्तु एवं जस्त्वसन्धिः. any vargiya vyanjanam is replaced by the third vargiya vyanjanam
at the end padante यत् अस्ति अस्तु परनिमित्तं किमपि परनिमित्तम् अन्ते इति पदस्य अन्ते तदनन्तरं अवसानम् अस्ति इति चिन्तयतु there is a pause after no प्राक् एव प्राक् ककारं गकारं भवति परन्तु द्वितीयपदं किमपि भवितुमर्हति वा आम् आम् अतः एव अन्ते इति उच्यते if it is at the end then you can apply this rule it does not matter what comes after इति okay परनिमित्तं स्वरः मृदुव्यञ्जनं न न न न अत्र अस्तु I know it is given below like this please do not get confused अस्तु एतदपि सम्यक् एव परन्तु there are अस्तु अहं कथं वदामि there are अस्तु इदानीं वयं किम् एतद् दृष्टवन्तः अत्र पश्यन्तु अस्तु अहम् इतोपि एकम् उदाहरणं दर्शयामि जगत् पतिः जगत्पिता किमपि जगत्पिता अत्र किं भवति प्रथमं जगत्पिता इति भवति जष्टसन्धेः कारणात् अनन्तरं पुनः जगत् प्लस् पिता इत्येव भवति चर्तसन्धेः कारणात् so you get the same form again iti chintayantu so whenever the following letter astu tat chartva sandhehe nimittam asti so the chartva sandhi has a paranimittam called karkasha vyanjanam karkasha vyanjanam is the first or second vargiya vyanjanani iti chintayantu kapha chatata kapha khar vyanjanani iti api te vadanti so it is ka kha cha cha ta tha ta tha pa pha these are the hard consonants when you say them it is hard that's why they are called karkasha vyanjanam for chartva sandhi kathora vyanjanani ityapi vadanti for chartva sandhi they are the nimittam they are the paranimittam and so if you have dakara it becomes takara again however in the paniniya krama the jashta sandhi applies here also but the chartva sandhi punah pravartate it applies after that and because of that you get this form jagat plus pita now if you don't want chartva sandhi to apply if you want to stop with just jastva sandhi then the nimittam for chartva should not be there and apart from astu so the first two varga pratamaha plus varga dvitiyaha iti karkasha vyanjanani iti nyayante varga avashishtaah sarve varga tritiyaha varga chaturthaah ete sarve mridu vyanjanani iti uchyante there are also some others in this but idanim varga vishaye eva vayam pashyamah karkasha vyanjanani mridu vyanjanani first and second is karkasha everything else is mridu itukte soft even when we pronounce we say ka kha it is a bit harsh sounding atah katora vyanjanam karkasha vyanjanam parantu
ग घ इति वयं वदामः चेत् मृदु अस्ति, इट् इस् साफ्ट् सौण्डिङ्ग् टु द इयर्स् इति चिन्तयामः। अतः तृतीयः चतुर्थाः पञ्चमाः सर्वे मृदुव्यञ्जनानि इति कथ्यन्ते। सो इफ् दिस् इस् अ मृदुव्यञ्जनं जगत् गुरुः इति चिन्तयन्तु, तर्हि चर्त्वसन्धिः विल् नाट् अप्लै. So the final form will be Jashtra Sandhi. It will remain like this. There won't be any further manipulation. Ataha atra kim uchyate is followed either by a vowel or a soft consonant, Mridu Vyanjanam. It is replaced by a letter of the third letter of the same varga. Iti atra uchyate. So it is said that if this is the Mridu Vyanjanam alone or swara, then you get it remains Jashtra Sandhi. Some other Sandhi does not apply. So that is why it is given like this. But if you study like this, there are too many cases. At least in my experience, it becomes very confusing. Even though it is correct. Astu. Atra, so in Paniniya Krama, if we go by the system of Panini, Jagat plus Pita, Tatra Jashtra Sandhihi Pravartate Eva. Jashtra Sandhihi applies. Parantu Tadanantaram Chartha Sandhihi api Pravartate. So the effect of Jashtra Sandhi is effectively lost because you have another Sandhi after it, Chartha Sandhihi. So, because it is effectively lost, they don't consider Jagat plus Pita to have Jashtra Sandhihi at all. This book does not consider it like that because the end product does not have this Dakara. And so, they say, they take the case where Chartha Sandhi does not apply it and only consider those as Jashtra Sandhihi. When does Chartha Sandhihi not apply? It does not apply when the Paranimittam is a Mridu Vyanjanam. It applies when it is a Karkashi Vyanjanam. It does not apply if it is a Mridu Vyanjanam. And so, if it is a Mridu Vyanjanam, only Jashtra Sandhihi holds. And that is why they have said only in these cases. Mridu Vyanjanam Paranimittam va? Paranimittam. Astu. In this case, it is Karkasha Vyanjanam. In this case, it is Karkasha Vyanjanam. So, according to this book, Jagat plus Pita will never have Jashtra Sandhihi. But in Paniniya Krama, that is not how it goes. There is Jashtra Sandhi, and after that, you have Chartha Sandhihi. If you know that is Jashtra Sandhi applies, tad anantaram Chartha Sandhihi also applies. Eva. Astu, whatever is convenient for you, you can study like that. But in my experience, this Paniniya Krama for this particular set of 4 sandhis is the easiest. You don't need to remember specific Paranimittam, Purvanimittam for anything except Chartha Sandhihi, and the final form comes very naturally. Is what I think. Ataha aham evam vadami. For Jashtra Sandhihi, do not think about what is the Paranimittam, Purvanimittam, kimapi. Just apply it. If after application there is some other Sandhi, that also you apply, and you will get the final form. And here, atra te kim vadanti, this Jagat plus Pita will not even come under Jashtra Sandhihi, because it just remains Jagat Pita. Tadapi Sammyakeva, and in the end it is correct only. But then you have to remember, only if this is Mridu Vyanjanam, the Jashtra Sandhi will apply to Sabha. Instead of remembering the exception, just remember consistently. Just remember, always apply all of these sandhis, you will get the end form. Astu, katamapi bhavantaha patitum shaknuvanti, and chinta nasti. Astu. Jagannathaha. Jagannathaha. Jagatnathaha. Jagatnathaha. Atra kim bhavati?
Jagannatha. Final is Jagannatha. That is Anunasika Sandhi, no? Anunasika, right? Yeah. Anunasika Sandhi. Anantaram vayam patamaha. Atra takarasya. Just. But pratamam jastva sandhi bhavet. It can become Jagat plus Natha. Tad anantaram Jagannatha iti bhavati. because na is mridu so Jastva Sandhi has to happen. Satyam. Jagannatha. Atra Jastvam Sandhi tad anantaram Jagannatha iti kimapi Anunasika Sandhi. Satyam. कोऽपि शब्दः आगच्छति अस्तु एवम् अत्र जस्त्वसन्धिः वयं पठितवन्तः तथा श्चुत्वसन्धिः श्चुत्वं नाम किं तस्य अस्माकं पुस्तके प्रथमः अत्र किं तद् ज्ञात्वा अत्रापि पुनः अहं लिखामि अत्र गतकक्षायां लिखितवान् इति चिन्तयामि तद् अस्तु तद् ज्ञात्वा अस्तु तत् ज्ञात्वा इति तद् ज्ञात्वा अत्र पुनः जकारः अस्ति पुनः अस्तु जकारः अस्ति कोऽपि अक्षरः अस्ति इति चिन्ता मास्तु अत्र तकारः पदस्य अन्ते अस्ति अतः निश्चयेन जस्त्वं प्रवर्तते जस्त्वम् अप्लैस् तद् ज्ञात्वा इति भवति अत्र जस्त्वम् अनन्तरं श्चुत्वसन्धिः इत्युक्ते चु द चवर्ग सब्स्टिट्यूशन is made corresponding chavarga substitution is made dakarasya क्रमशः chavarge कः अक्षरः जकारः तृतीयः तज् ज्ञात्वा इति श्चुत्वसन्धिः प्रवर्तते अन्ते तद् ज्ञात्वा इति भवति अत्र वयं तद् ज्ञात्वा इति भवति एवम् अतः एवं क्रमशः वयं कुर्मः चेत् क्लेशः न अनुभूयते इति मम अनुभवः so it becomes easy you don't also need to remember some specific rules exceptions iti sarvam jastvam tad anantaram schutvam iti tad anantaram chartvam api bhavet chartvam iti chete if this has to be a karkasha vyanjanam so only for chartvam you have to remember paranimitam and that is the karkasha vyanjanam paranimitam karkasha vyanjanam itukte वर्ग प्रथमः वर्ग द्वितीयः इति बट अत्र जकारः कर्कश व्यञ्जनेषु अन्तर्भूतः नास्ति इट इज नॉट इट इज अ मृदु व्यञ्जनम् इट इज नॉट कर्कश सो चर्त्वम् अत्र न प्रवर्तते इट डस् नॉट हैपन अतः एंड फॉर्म तद् ज्ञात्वा इत्येव अस्तु वा अवगतम् So Anunasika Sandhi will become a special case when you do this? Anunasika Sandhi, Anuswara Sandhi, they also have a particular order. Tad tatra yada gachamah tatra charcham kurmah. But typically the Vyanjana Sandhis work together to get the final form. It's not like for Saraswara Sandhi, prayah ekah eva sandhi pravartate. Danim kim
महा ईशः महेशः तत्र गुणसन्धिः एव प्रवर्तते अन्ये सन्धयः न प्रवर्तन्ते परन्तु व्यञ्जनसन्धिषु तत्र तथा नास्ति there are often many Vyanjana Sandhis that you have to apply one by one. That is called prakriya. Prakriya iti uchyate vyakaranasya. Vyakarane prakriya ityukte the manipulation to get from the start to the end. Saha prakriya iti uchyate. So the prakriya for yeah, this rule you said. Are you saying it will not cover every Vyanjanam or some of them only? Every Vyanjana Sandhi? It will cover these four sandhis. And these four sandhis, Jastvam, Chutvam, Shtutvam, Chartvam. But there are also other sandhis that work along with these sandhis sometimes. Like this Jagannatha, Anunasika Sandhi. तदपि वयं पठामः अग्रे पठामः कथं जानाति अन्य कोऽपि सन्ति आगच्छति वा न वा कथं तस्य निमित्तम् अस्ति वा इति वयं पश्यामः तस्य निमित्तम् अस्ति वा इति निमित्तं स्थानि किमपि अस्ति वा इति पश्यामः अस्तु इदानीं वयं किं कुर्मः अस्तु इदानीं वयं अस्तु ष्टुत्वसन्धिः अवशिष्यते चर्त्वसन्धिः अवशिष्यते सन्धिद्वयं वयं अग्रिमे वर्गे द्रक्ष्यामः इदानीं अस्तु समयः जातः परन्तु किञ्चित् समयं स्वीकृत्य अहम् एकं लौकिकन्यायं वदामि हास्यकरः एषः लौकिकन्यायः अतः किञ्चित् वयं पठामः अत्र येषां समीपे पुस्तकम् अस्ति चेत् अत्र 79 पुटे एषः न्यायः अस्ति अहम् इदानीं वदामि श्वश्रु निर्गच्छ उक्ति निर्गच्छोक्ति अस्तु एतद् इदानीं मास्तु श्वश्रु निर्गच्छोक्ति न्यायः इति श्वश्रु निर्गच्छोक्ति न्यायः एतद् विभज्य I split it up and wrote but actually this निर्गच्छोक्ति न्यायः इति अस्तु इदानीम् एतत् शृण्वन्तु एकं गृहम् अस्ति इति चिन्तयन्तु तत्र एकः कुटुम्बः निवसति कुटुम्बे श्वश्रूः अस्ति श्नुषा अस्ति श्वश्रू इत्युक्ते मदर् इन् लॉ श्नुषा इत्युक्ते डाटर् इन् लॉ इति चिन्तयन्तु अस्माकं भारतदेशे एषः बहु किं प्रसिद्धः प्रसङ्गः अस्ति मदर् इन् लॉ डाटर् इन् लॉ श्वश्रू निर्गच्छ उक्ति न्यायः इदानीं किं भवति गृहं तत्र एकः भिक्षुकः भिक्षां याचयितुं तत्र गृहम् आगच्छति सः भिक्षां याचते भवति भिक्षां देहि इति सः प्रार्थयति कृपया भिक्षां ददातु देहि इति सः प्रार्थयति किं भवति तत्र श्नुषा अस्ति डाटर् इन् लॉ अस्ति सा पश्यति भिक्षुकं पश्यति किमपि नास्ति दातुं किमपि नास्ति अतः सा वदति अस्तु भवान् निर्गच्छ इतः निर्गच्छ मम समीपे किमपि नास्ति अत्र दातुं निर्गच्छ इति सः इति
स्नुषा वदति अस्तु तद् एषः प्रसङ्गः एषः श्वश्रूः अपि तत्र अस्ति द मदर् इन् लॉ सा पश्यति इदानीं स्नुषा वदति भिक्षुकं प्रति अस्तु किमपि नास्ति भवान् निर्गच्छ इति स्नुषायाः कोपः जायते सा भिक्षुकं पुनः आह्वयति मदर् इन् लॉ श्वश्रूः सम्यक् श्वश्रूः पुनः आह्वयति भिक्षुकम् आह्वयति सा वदति अस्याः इत्युक्ते स्नुषायाः अधिकारः नास्ति भवन्तं निर्गमयितुं तस्याः अधिकारः नास्ति अतः भवान् कृपया पुनः अत्र आगच्छतु इति भिक्षुकस्य सन्तोषः सः चिन्तयति अस्तु सा मह्यम् अथवा माम् आह्वयति किमपि सा ददाति प्रायः इति चिन्तयित्वा सः पुनः तत्र गच्छति भिक्षुकः परन्तु श्वश्रूः वदति अस्तु इदानीं भवान् निर्गच्छ त्वं निर्गच्छ मम समीपे किमपि नास्ति परन्तु मम एव अधिकारः अस्ति वक्तुं स्नुषायाः अधिकारः नास्ति इति सा वदति एवं भिक्षुकः निर्गच्छति एषः एव श्वश्रू निर्गच्छ उक्तिन्यायः श्वश्रू निर्गच्छोक्ति न्यायः कस्मिन् सन्दर्भे एतस्य प्रयोगः इत्युक्ते यदा एकं सुलभं कार्यम् अस्ति परन्तु तद् कर्तुं बहवः नियमाः सन्ति इदानीं यत् आङ्ग्लभाषायां वयं वदामः रेड् टेप् अथवा ब्यूरोक्रेसी इति यत् वदामः कार्यं तु सुलभमेव स्यात् परन्तु तत् कर्तुं बहवः नियमाः सन्ति इदानीं स्नुषा तस्याः श्वश्रोः अस्तु तस्याः किम् अधिकारम् अस्तु तस्याः अनुमतिं स्वीकृत्य एव सा वक्तुं शक्नोति इति सो शी through proper channel अस्तु एवं इदानीम् अस्माकं सर्वकार्ये अस्तु सर्वकारे अपि बहु प्रसिद्धः एषः इट् विल् बि अ सिम्पल् थिङ्ग् परन्तु ते वदन्ति अस्तु एवं करोतु इति अतः तेषु सन्दर्भेषु एषः न्यायः एतस्य न्यायस्य उपयोगः अस्ति इति इदानीम् अत्र येषां समीपे पुस्तकम् अस्ति कृपया कोऽपि अथवा कापि तत् आङ्ग्लभाषायां यत् अस्ति तद् कृपया पठतु अस्मिन् पुटे अस्तु हेमा महोदय भवती एव इंग्लिश 79 श्वश्रू निर्गच्छोक्ति न्यायः श्वश्रूः is mother-in-law निर्गच्छोक्तिः is saying go away. A beggar went to a house where the daughter-in-law turned him away. Crestfallen, he moved on. Meanwhile, the mother-in-law who came out took the daughter-in-law to task for what she had done and called the beggar back. He came back in the hope that he would get alms, but the mother-in-law said, "You fellow, I am the boss in this house. This girl has no authority to send you back. I am saying now, I won't give you anything. Get lost." When an easy method to accomplish a task is condemned and by a laborious method the same goal is achieved, this maxim may be quoted. अस्तु अत्र किञ्चित् भिन्नरीत्या दीयते इट् इस् सेड् इन् अ स्लैट्लि डिफरेण्ट् वे अहं
You get the same result, but through a laborious process instead of a simple. आम् आम् परन्तु मया कुत्रापि दृष्टम् अत्र श्वश्रु निर्गच्छोक्तिज्ञायः अस्तु प्रायः जनेव महोदय भवतः समीपे तत्र पुस्तकम् अस्ति किल न्यायविषयस्य पुस्तकं तत्र एतस्य विषये किमपि अस्ति चेत् कृपया अस्माकं गणे प्रेषयतु आम् महोदय अस्तु धन्यवादः अत्र Maxim illustrates mother-in-law's supremacy, rather autocratic rule or dictatorship. Even the justified refusal of daughter-in-law requires confirmation and sanction of mother-in-law. अस्तु तर्हि कथञ्चित् अपि उपयोक्तुं शक्नुमः जने महोदयः किमपि प्रेषयति तत्रापि किं दत्तम् इति वयं द्रक्ष्यामः अस्तु अत्र प्रश्नाः सन्ति वा कस्मिन्नपि विषये अस्तु नो चेत् वयम् अद्य समापयामः अग्रिमे वर्गे अनुवर्तयामः अस्तु अहं मङ्गलश्लोकं वदामि ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ॐ शान्ति शान्ति शान्तिः हरिः ओम श्री गुरुभ्यो नमः हरिः ओम अस्तु सर्वेभ्यो धन्यवादाः नमस्काराः च अग्रिमे सप्ताहे धन्यवादः महोदय धन्यवादः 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 recording of the previous class आम् न आरोपितवान् अहं करोमि इदानीं करोमि thank you धन्यवादः Thank you. thank you